अस्तु मान्यः। तर्हि मङ्गलाचरणं भवतु। ॐ विश्वानि देवसवितर्दुरितानि परासु वा यद्भद्रं तन्न आसु वा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हरितवन्तोऽष्टुयमानोऽप्यगुणो विभुर्विजयते तराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्याय पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो नभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। वयं तावत् स्वरसम्बद्धानि सूत्राणि पठन्तः स्मः। कानिचन सूत्राणि गते पाठे अस्माभिः पठितानि। तत्र यथा कितः सावेकाचस्तृतीयादिर्विभक्तिः। हम्म। अद्य अग्रिमं सूत्रं पठामः प्रत्ययस्वरसम्बद्धम्। तत्सूत्रं भवत्येवम्। अ, क्षणमेकम्। अन्तोदात्तादुत्तरपदादन्यतरस्यामनित्यसमासे इति। पश्यामः किं कथयति एतत् सूत्रम्। सूत्रस्य पदच्छेदः द्रष्टव्यः सर्वादौ तु। अन्तोदात्तात् पञ्चमी विभक्तेः एकवचनम्। उत्तरपदात् इत्यपि पञ्चम्यन्तम्। अन्यतरस्याम् सप्तमी विभक्ति प्रतिरूपकम् अव्ययम्। अनित्यसमासे सप्तम्यन्तम्। अन्तः उदात्तः यस्य सः अन्तोदात्तः तस्मात् अन्तोदात्तात् इति बहुव्रीहिः। उत्तरं च तत्पदं च उत्तरपदं तस्मात् उत्तरपदात् इति कर्मधारयः। नित्यश्चासौ समासश्च नित्यसमासः। तस्मिन् एकक्षणं नित्यश्चासौ समासश्च। हा नित्यश्चासौ अनित्यसमासे इति अस्ति खलु पदम्। नित्यश्चासौ समासश्च नित्यसमासः न नित्यसमासः अनित्यसमासः। हम्म, कर्मधारय गर्भनय तत्पुरुषसमासः अनित्यसमासे इति पदे अस्ति। हा कर्षात् त्वतो ह्योऽन्तोदात्तः इत्यतः उदात्तः इत्यनुवर्तते। सावेकाचस्तृतीयादिर्विभक्तिः इत्यतः एकाचस्तृतीयादिर्विभक्तिः एतावान् सूत्रांशः अनुवर्तते। सौ इति पदवर्जं सूत्रम् अनुवर्तते। ततः आम्, कः तावत् सूत्रस्य अर्थः पश्यामः। नित्याधिकारविहितसमासात् अन्यत्र यदुत्तरपदम् अन्तोदात्तम् एकाच् ततः परा तृतीयादिर्विभक्तिः उदात्ता वा स्यात् इत्यस्ति। आम्। तर्हि विषयः एषः यत् हम्म, नित्याधिकारविहितसमासात् अन्यत्र नाम अनित्यसमासः। तर्हि नित्यसमासाः कुत्र कुत्र भवन्ति किं भवन्तः जानन्ति वा? तत्र अस्ति, पश्यन्तु कुत्र।
विभाषा इत्यतः पूर्वं तत्र समासः विभाषा आपापरिवहिरञ्जवः पञ्चम्या इत्यादिकमस्ति खलु किमपि पश्यामि आम् आम् महोदय सत्यं। तत्र पश्यन्तु समासः सुभामन्त्रिते परान्वस्वरे तस्मात्। आपापरिवहिरञ्जवः पञ्चम्य ओहो किं जातम् क्षम्यताम्। श्रूयते खलु आम् आम् श्रूयते महोदय। सम्यक् सम्यक् अपपरि परिवहिरञ्जवः पञ्चम्या तथैव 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 हा। विभाषा तर्हि इतः पूर्वं ये उक्ताः समासाः ते समासाः नित्यसमासः। नित्यसमासाः इत्युच्यते एवं खलु विभाषा अत्र आसीत् खलु सः विचारः कुत्र एतत् सामर्थ्यादेव प्राचीनानां नित्यसमासत्वं सम्यक् सम्यक् सुप्सुपेति तु न नित्य अस्तु भवतु नाम विभाषा इति सूत्रतः प्राचीनानि यानि सूत्राणि प्राचीनानि नाम प्राक्तनानि प्राक्तनानि नाम इमानि यानि उपरि वर्तन्ते एतानि नित्यसमासस्य उदाहरणानि भवन्ति अपि च तदपि उक्तं खलु तत्र समासप्रकरणे उम्, नित्यसमासस्य लक्षणं भवति अस्वपदविग्रहः अनित्यसमासस्य लक्षणं स्वपदविग्रहः एवमपि तत्र समासप्रकरणे चर्च्यते भवतु आदौ अत्र उदाहरणादिकं पश्यामः ततः परम् आगच्छामः तर्हि नित्यसमासे एतद् न भवति किन्न भवति यदेतेन सूत्रेण उच्यमानः उदात्तत्वविधानं यदुच्यमानम् अस्ति तर्हि नित्याधिकारविहितसमासात् अन्यत्र नाम तस्मात् अन्यत्र तस्मात् अन्ये ये नित्यसमासाः न सन्ति तेषु समासेषु यदुत्तरपदम् उत्तरपदमपेक्षितम् अन्तोदात्तमपेक्षितम् एकाच च अपेक्षितं किम् उत्तरपदम् तादृशात् उत्तरपदात् परतः या तृतीयादिः विभक्तिः सा उदात्ता भवति इति एकक्षणम् नित्यविषये एषः किमपि कथयति वारमनोरमाकारः पश्यामि नित्यशब्दस्य स्वरितत्वेन अधिकारगत्या नित्याधिकारविहितसमासः एव गृह्यते इत्यतः नित्येत्यादि इदं च वृत्तिपदमञ्जर्योः स्पष्टम् अस्तु तासु व्याख्यासु तत् उक्तं स्यात् भवतु तर्हि उदाहरणं पश्यामः परमवाचा इति अस्ति उदाहरणम् परमाचासौ वाक्च कर्मधारयः भवति आम् एषः नित्यसमासः नास्ति परमा वाक् एवमपि खलु प्रयोक्तुं शक्नुमः तर्हि आम् आम् महोदय। प्रकृते परम यः शब्दः सः एकाच् अस्ति उत्तरपदं वाच् इति पूर्वपदं परम इति अस्ति सः अनेकाच् अस्ति उत्तरपदं वाच् इति यदस्ति सः तत् अनेकाच् अस्ति ततः परतः परमवाच् टा टा इत्यस्य अवशिष्यते अतः अन्तोदात्तादुत्तरपदादन्यतरस्यामनित्यसमासित्यनेन सूत्रेण सा टा इति विभक्तिः उदात्ता भवति अतः परमवाच परमवाचा इति स्थिते चा इत्यत्र विद्यमानः यः आकारः सः उदात्तः जायते ततः अनुदात्तं पदमेकवचनमित्यनेन अन्ये ये स्वराः सन्ति ते स्वराः अनुदात्ताः सम्पद्यन्ते तर्हि सूत्रार्थं पश्यन्तु किमुक्तं नित्याधिकारविहितसमासादन्यत्र यदुत्तरपदम् अन्तोदात्तमेकाच् वाच् इति यः शब्दः सः अन्तोदात्तः भवति वकारोत्तरवर्ती आकारः सः उदात्तः अस्ति फिषोऽन्त उदात्तः इत्यनेन इति गते पाठे चर्चितमासीत् खलु तथा अत्र अवगन्तव्यम् एवम् अस्ति विशेषः एतत्तु परमवाच् इत्यस्य एव भवति वा परमवाचा अन्ये उदाहरणानि अपि भवितुम् अर्हति न महोदय। सन्ति अत्र पाठः लुप्तः अस्ति इति चिन्तयामि एकवारं पाठान्तरं पश्यामि अन्तो दात्तादुत्तर एकक्षणम् अत्र आयान्ति अन्तो दात्ता अत्र पश्यन्तु
सिद्धान्तकौमुदी न एकमेव उदाहरणं दृश्यते खलु। एवं वा? अस्तु। पर्याप्तं खलु, नाम एकमेव तत्र नाम एतादृशम् एतादृशानि अन्यानि उदाहरणानि अस्माभिः स्वयं द्रष्टुं शक्यन्ते तावदेव। टीकायाम् अस्ति तत्र परमत्वचा इत्यादिकं तत्र तथा उक्तमस्ति। त्वक् शब्दः अपि अन्तोदात्तः एव अस्ति। अन्तोदात्तात् किम् अत्र प्रत्युदाहरणानि अपि सन्ति। अस्तु। न तत्पुरुष इत्यादि एतत् अथ एषा तु तत्त्वबोधिनी एषा अस्ति तत्र बालमनोरमा अत्र अस्ति। नैव अस्तु तर्हि व्याख्यासु अन्यानि उदाहरणानि द्रष्टुं शक्यन्ते। सम्यक्। महोदय, सम्यक् अस्ति। अग्रे गच्छामः। अवश्यम्। ऊडिदम् कुत्र अस्ति अत्र सूत्रं पश्यामः। हा, अग्रिमादग्रिमं सूत्रम् अस्ति एतत्। ऊडिदं पदाद्यपुमै ऊडिदं पदाद्यपुम्रैद्युद्भ्यः ऊडिदं पदाद्यपुम्रैद्युद्धः किमस्ति एतत् पश्य विग्रहादिकं पश्यतु तत्र एकपदात्मकमेव सूत्रम् एतदस्ति। पञ्चमी विभक्तेः बहुवचनान्तम् अस्ति। पदादि मध्ये श्रूयते खलु। तर्हि पद् पद् आदिः येषां ते पदादयः पश्यामः। ऊठ च इदं च जष्ट्वादिसन्धिकार्यं कृत्वा ठकारस्य डकारः जायते। ऊठ च इदं च पदादिश्च अप् च अप् पकारान्तः अप् पुं च रै रैश्च पुं रै दिव च एतेषाम् इतरेतरयोगद्वन्द्वः अस्ति। ऊडिदं पदाद्यप्पुम्रै दिवः तेभ्यः ऊडिदं पदाद्यप्पुम्रै दिभ्यः। पश्यन्तु कथं पाणिनेः सूत्राणि श्रोतुं कानिचन विचित्राणि अपि भवन्ति। अन्तोदात्तादुत्तरपदादनेतरस्यामनेति समासे इत्यतः अन्तोदात्तात् इत्यनुवर्तते। अपि च इतः प्राक्तनं सूत्रं सद्यः एकं त्यक्तं खलु अञ्चेश्छन्दस्य सर्वनामस्थानं ततः असर्वनामस्थानम् इत्यनुवर्तते। उदात्तः इति कर्षात् ततो भञ्योऽन्तोदात्त इत्यतः अनुवर्तते। सावयिकाचस्त्रितया विभक्ति ततः विभक्तिः इति अनुवर्तते। सूत्रस्य अर्थः कः इति चेत् हम्म, एभ्यः असर्वनामस्थानविभक्तिरुदात्ता सरलः अर्थः शेषपूरणेन अर्थः उक्तः अस्ति। एभ्यः केभ्यः एते ऊडादयः ऊठ इत्यादयः। हम्म। असर्वनामस्थानविभक्तिः का इति चेत् सर्वनामस्थानविभक्तिः यदा ज्ञाता भवति तदा असर्वनामस्थानविभक्तेः विवेकः स्वतः भवति। शिसर्वनामस्थानं सुडनपुंसकस्य तावदेव। हम्म। नाम तद्विहाय अन्यत् असर्वनामस्थानविभक्तिः भवति इति भावः। उदाहरणं पश्यामः। पृष्ठौहः पृष्ठौहा पृष्ठौहा इति तृतीयाविभक्ते बहुवचनं भवति। पृष्ठवाट् पृष्ठवाहौ पृष्ठवाहः। एतत्तु वृद्धिसन्धि उदाहरणे अपि आम् अस्ति आम् किल महोदय तत्र? आम् पृष्ठवाहं पृष्ठवाहौ पृष्ठौहः। पृष्ठवाहः। आम् आम् आम्। द्वितीया बहुवचनं पृष्ठ ऊह वाहः वाह ऊठ इत्यनेन सम्प्रसारणादिकं भवति। पृष्ठ ऊह अस् पृष्ठ ऊहस् इति स्थिते अस् नाम शसः अस् सः ततः वृद्धौ पृष्ठौ हस् सस्य ऋतुविसर्गः सति पृष्ठौ हः इति रूपं सिद्धं भवति। तृतीया विभक्तेः एकवचने पृष्ठौ हा इति च जायते।
टा इति भवति। अस्तु, अस्माकं कार्यं किमस्ति अत्र? अस्माकं किमपि नास्ति, एभ्यः सर्वनामस्थानं शस् इति असर्वनामस्थानविभक्तिरस्ति, टा इत्यपि असर्वनामस्थानविभक्तिरस्ति, अतः उदात्तविधानं भवति। अनुदात्तं पदमेकवर्जम् इत्यनेन प्रष्ठौ प्रष्ठौ इत्यत्र विद्यमानः स्वरः कः भवति? अनुदात्तः भवति। तावदेव। पूर्वस्मिन् सूत्रे तु तृतीयविभक्तेः उल्लेखः अस्ति। अस्मिन् आम् उदाहरणे आम् आम्, अत्र तु शस् इत्यस्य शस् एव अस्ति वा अन्ये अपि सन्ति? एभ्यः सर्वनामस्थानविभक्ति उदात्तः इति उक्तम्, अतः तत्र पञ्चस्थानानि उक्तानि वा तत्र? सुवोच समौट् शस् कथं भवति? सर्वनामस्थानं न भवति। असर्वनाम। असर्वनामस्थानमिति अस्ति न असर्वनामस् असर्वनाम ओ अस्तु अस्तु अस्तु, एभ्यः असर्वनामस्थानम् अस्तु, शस् आरभ्य भवति, अस्तु आम्। समीचीनम्। तर्हि तत्र पूर्वस्मिन् सूत्रे एव वक्तुं शक्यते किल, तत्र तृतीयविभक्तिः अपि अस्मिन् आगच्छति किल। प्रा प्राक्तनं सूत्रं तु भिन्नम् अस्ति, अञ्चेः प्राक्तनम्। शब्दस्य सर्वनामस्थानम् इत्यस्ति। अस्तु। अञ्चेः परा विभक्तिः उदात्ता भवति तत्र एव। तद् नास्ति महोदय, अन्तोदात्त उत्तरपदात् अन्यतरस्याम् सः नित्यसमासे तु इति। समासविषयः। तत्रापि समासः भवति न, उष्टः उपसर्ग न, तत्र तु समासः नास्ति, उपसर्गक्रिया उपसर्गः पृष्ठं वहति इति पृष्ठवात्। ष्टौहः उपपदसमासः। उपपदसमासः अस्ति किल। पृष्ठं वहति इति पृष्ठवाट् इति भवति। तर्हि तत्रापि भवितुमर्हति। निमित्तेषु भेदः अस्ति खलु, तत्र किमुक्तम्? अन्तोदात्त नित्यसमासः न उत्तरपदान्त। अपेक्षितः, उत्तरपदम् अन्तोदात्तम् अपेक्षितम्, एकाच् हम्म, चापेक्षितम् इत्यादिकम् अस्ति। किञ्च अस्तु। ऊठः एव विषयः नास्ति, अत्र अन्येपि सन्ति, इदम् इत्यादिकम्। हा हा, अस्तु, पक् अन्ये अपि सन्ति, पक् सत्यं सत्यम्। अतः अन्यानपि एकवारं विचारय। ततः परं पश्यामः यत् किम् अन्तोदात्त इति सूत्रेणैव अथवा तस्मिन् सूत्रे एव अन्तर्भावेन एतदपि एकसूत्रता यदि क्रियते तर्हि भवति स्म वा इति। परन्तु एवमस्ति, अन्तोदात्त इत्यत्र हम्म, हा, तृतीयादिर्विभक्तिः उदात्ता इत्युक्तम्। अत्र तु असर्वनामस्थानविभक्तिः इत्युक्तम्। असर्वनामस्थानविभक्तयः च केवलं शस् एव न भवति। अन्ये अपि भवन्ति। सुऔजस् अम् औट् शस्, सुऔजस् अम् औट्, एते पञ्च अपि असर्वनामस्थानसंज्ञकाः भवन्ति यदि नपुंसकलिङ्गात् विहिताः भवन्ति। सुडनपुंसकस्य सुट् अनपुंसकस्य। सकस्य सति। अतः प्रयोजनमस्ति अस्य सूत्रस्य पृथक्करणस्य। सम्यक् सत्यम्। वार्तिकमस्ति अत्र, ऊढ्युपधा ग्रहणं कर्तव्यम् इति। नाम तत्र प्रकृतसूत्रस्य यः ऊठ इति शब्दः पठितः अस्ति प्रकृतसूत्रे, तस्मिन् उपधा शब्दस्यापि ग्रहणं कर्तव्यम् इति। नाम ऊठ इत्यस्य यः ऊकारः अस्ति सः उपधाभूतः भवेत्। यथा पृष्ठ ऊह अस्, पृष्ठ ऊहस् इत्यत्र वृद्धिः क्रियते खलु, तर्हि पृष्ठ ऊह वृद्धिः भवति, पृष्ठौः अस्, शसः अस् अवशिष्यते। तर्हि ऊह इत्यत्र यः ऊठ अस्ति सः उपधाभूतः अस्ति, अलोन्त्यात् पूर्व उपधा इत्यनेन तस्य उपधात्वम् अस्ति। अतः एषः ऊठ यदा पृष्ठौः इत्यत्रापि तथैव, एषः ऊठ यदा स्वयम् उपधासंज्ञावान् अथवा उपधासंज्ञकः भवति तदैव अत्र वृद्धिः, क्षन्तव्यं, तदैव अत्र एषः स्वरः अन्तोदात्तस्वरः विभक्ते। यदि एषः ऊठ उपधाभूतः न भवति तदा तु अत्र
उदात्तता न भवति। अत एव उक्तम् इह मा भूत्। अत्र यथा न स्यात्। अत्र नाम कुत्र? अक्षद्युवा अक्द्युवे इत्यत्र न न भवेत्, यतः अत्र यः ऊठ् अस्ति सः उपधाभूतः नास्ति। ऊट् उपधाभूतः कथं भवति? एकः एव वर्णः उपधाभूतः भवेत् न महोदय? हम्म, ऊट् उपधा ग्रहणं कर्तव्यम् इत्युक्ते तत्र किं विवक्षितम्? उपधा तु अन्त्यात् अचः परः अन किम् अन्त्यात् अचः किमस्ति? अलोन्त अलोन्त्यात् पूर्व उपधा। तत्र ऊट् इति उपधा कथं भवति? ऊकारः उपधा भवेत् वा ऊठ् स्वयम् उपधाभूतः भवेत्। इत्युक्ते? तत्र यत् पृष्ठौ इत्यत्र वाः सम्प्रसारणेऽपि ऊठ् अस्ति ननु एवम् उच्यते ननु तत्र ऊठ् परन्तु उपधा एव अस्ति एवम्। हम्म, पृष्ठ ऊह इति स्थिते यः ऊ अस्ति हम्म। सः उपधावर्णः अस्ति। हाँ तत्तु सत्यं, परन्तु ऊट् उपधा इति वक्तव्यं वा ऊकारः उपधा भूतः इति न वक्तव्यं वा? न, ऊठः विषये उच्यते। अस्तु। तद् कदाचित् प्रत्युदाहरणं दृष्ट्वा इतोपि स्पष्टं स्यात्। अस्तु अक्षद्युवा अस्तु। अक्षद्युवे इति। हम्म। हम्म, हाँ, अत्र अक्षदिव इति शब्दः सम्यक्। तस्मात् क्विप् प्रत्ययस्य विधानं भवति। अक्षदिव वकारान्तः पश्यामः। ततः एकं सूत्रमस्ति छो षूडनुनासिके च। अनेन सूत्रेण ऊठः निपातनं क्रियते। छो षूडनुनासिके च। तर्हि प्रकृते अक्ष दिव इति अस्ति खलु स्थितिः। अक्षदिव इति शब्दः वर्तते छोः षूडनुनासिके च इत्यनेन ऊठः निपातनं कृतं। तर्हि का स्थितिः जाता? अक्ष दि ऊ व। ततः यण् भवति अक्ष न दि इत्यत्र यः इकारः ऊठः च ऊकारः अत्र यण् भवति अक्ष द्युव पुनः टा अक्षद्युवा इति जायते। व्याख्याता किं कथयति पश्यामि। हाँ, विभक्तेः आद्युदात्तत्वं न ततः अक्षैः दीव्यतीति क्विप् सम्यक्। अन्तरङ्गत्वात् ऊठ् यण् छो षूडनुनासिके च। उपधमासत्वात् कृतस्वरेण अन्तोदात्तो यम्। एकक्षणम् एकक्षणम्। पृष्टौ उपधाभूतः ऊठ् गृह्यते न तु अन्त्य इत्यर्थः। अन्त्यः ऊठ् न गृह्यते, उपधाभूतः एव ऊठ् गृह्यते। तर्हि अक्षदिव इत्यत्र एकक्षणम् अक्षद्युवा हा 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 हाँ छोः षूडनुनासिके च इत्यनेन सूत्रेण वकारस्य स्थाने खलु ऊठः विहितः। एकवारं सूत्रार्थं पश्यामः, इतोपि स्पष्टतरः विषयः भविष्यति। सूत्रपाठः शूट् शूट् छोः षूडन् पश्यन् छ इत्येतस्य सत्तुकस्य वकारस्य च स्थाने यथासङ्ख्यं श ऊठ्। सम्यक् सम्यक्। तर्हि प्रकृते किं भवति इति चेत् यः ऊठ् अस्ति सः ऊठ् वकारस्य स्थाने भवति। अत्र पश्यन्तु, अत्रापि अस्ति उदाहरणम्। अक्षदिव इति शब्दे यः वकारः अस्ति तस्य स्थाने ऊठ् इति भवति। ऊठः ऊ इति अवशिष्यते। अक्षद्यू इति जायते।
परन्तु तृतीया विभक्तेः एकवचने अक्षद्यु आ नाम अक्षद्दि उ यण तु जातः अक्षद्यु इति जातः ततः तृतीयविभक्ते एकवचने अक्षद्यु आ इति स्थिते एषः वकारः कुतः आगतः कः अत्र पश्यन्तु अक्षद्युवा उवङ् भवति वा अचिष्णु धातु ब्रुवां वा महोदय? हा एतद् दिव् धातुरपि अस्ति खलु हा दिव् धातु अपि अस्ति अतः उवङ् अचिष्णुधातुः इत्यनेन हा उवङ् हा आदेशः उवङ् आदेशः भवति। अक्षद्य उव अक्षद्युवा इति हा विषयः कः अत्र कः विषयः अपेक्षितः अत्र विषयः एवमस्ति यथा प्रष्टौहः इत्यत्र ऊठ उपधाभूतः तद्वद् अत्र ऊठ उपधाभूतः नास्ति परन्तु अन्तिमः अस्ति अक्षदिव इत्यत्र वकारस्य स्थाने यदा ऊठ जातः तदा अक्षदि उ यणकृत अक्षद्यू ता तर्हि अक्षद्यू इत्यत्र यः ऊठ अस्ति सः तु उपधाभूतः नास्ति तत्र तु सत्यम्। उपधा यकारः अस्ति अतः वार्तिकेन ऊठ्युपधः ग्रहणं कृतमिति वार्तिकेन उपधाभूतः ऊठ यदि अस्ति प्रातिपदिके तदा एव ततः परतः विभक्तिः उदात्ता भवति असर्वनामस्थानविभक्तिः यदि सः उपधाभूतः नास्ति अन्त्यः अस्ति तर्हि तु विभक्तिः उदात्ता न भवति हा, इति अत्र अवगन्तव्यम् अन्ते उदात्तः नास्ति इति एव अस्ति हा, किल तर्हि उपधाभूतः अक्षद्यु नास्ति। इति शब्दः भिषोन्त उदात्तः इत्यनेन उदात्तः भवति सम्यक् आं ततः महोदय अवगतम्। उदात्तादनुदात् क्षन्तः शेषनिघातः उदात्तादनुदात्तस्य स्वरितः इत्यनेन वा इत्यत्र विद्यमानः आकारः स्वरितः एवमेव विचारः अक्षद्युवे इत्यत्रापि अस्ति अस्तु। स्पष्टम् आं महोदय स्पष्टम्। हम्म, अग्रे कथयति इदं नाम इदं शब्दस्य उदाहरणमुच्यते ऊढि ऊडिदम् इति अस्ति खलु इदं तर्हि इदम् इत्यस्य किम् उदाहरणमस्ति तत् पश्यामः हम्म। एभिर्नृभिर्नृतमः इति किमपि अस्ति अत्र एभिः इति इत्यत्र अस्ति विचारः इदं शब्दात् एभिः इति तृतीयाविभक्ते बहुवचने भवति तर्हि भिसः यः भकारोत्तरवर्ती इकारः तस्य उदात्तता भवति शेषनिघातः भवति एभिः तावदेव स्पष्टम् आं समीचीनमस्ति। अग्रे किं कथयति तद् पश्यामः अन्वादेशेन अन्वादेशः पठितः स्यात् भवद्भिः इदमोऽन्वादेशेषनुदात्तस्तृतीयादौ इति आं महोदय पठितमस्ति। कुत्र अस्ति महोदय एतत् सूत्रम्? सुबन्तप्रकरणे सुबन्त आम् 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 परन्तु तत्र कस्मिन् अन्वादेशस्य लक्षणमपि तत्र किञ्चन उक्तम् अस्ति कस्मिन् शब्दः तत्र निरूपणे? त्वं तत्र युष्मदस्मत् आम् शब्दः आम् आम् सत्यं सत्यम्। इदमोऽन्वादेशेषनुदात्तस्त्रियादौ इदं इदं शब्दस्य शब्दस्य एतत् एतत्तु इदं इदं शब्दस्य शब्दस्य अनेन एनेन किमपि एवं रूपाणि तत्र भवन्ति हा। तर्हि तादृश अन्वादेशः अन्वादेशे न भवति किन्न भवति एतन्न भवति एतत् किन्न भवति विभक्तेः उदात्तत्वविधानं न भवति कुतः कथयति अन्तोदात्तात् इत्यनुवृत्तेः इति कथयति हम्म न तत्र अन्वादेशप्रसङ्गे इदं शब्दात् विहिता या विभक्ति सा उदात्ता न भवति यतः गतसूत्रात् प्रकृते अन्तोदात्तात् इत्यनुवर्तते हा तत्र अस्ति खलु इदमोन्वादेशे शनुदात्तस्तृतीयादौ हा तत्र अनुदात्तविधानं पठितम् अस्ति हम्म। इदानीम् एतस्याः पङ्क्तेः ज्ञानाय इदमोन्वादेशे शनुदात्तस्तृतीयादौ चेत् तस्य सूत्रार्थः स्मर्तव्यः स्यात् सम्यक् यतः तेन सूत्रेण अनुदात्तः अश् विधीयते
अतः सः तु अनुदात्तः अस्ति अन्वादेशरूपेण। तत् सूत्रमेकवारं पठन्ति, तदेव तदेव अत्र उक्तम् अस्ति। न च तत्र अन्तोदात्तताप्यस्ति इति वाच्यम्। कुत्र? अन्वादेशप्रसङ्गे। यतोहि इदमोऽन्वादेशेषुदात्ततृतीयादौ इति सूत्रेण अनुदात्तस्य अशो विधानात्, तेन तु अनुदात्तः अश् विहितः अस्ति। इदमः स्थाने, एवं खलु? तस्य सूत्रस्य एकवारं दर्शनं कुर्मः एव, स्मरणं भविष्यति। इदमोऽन्वादेशेषनुदा, अत्र पश्यन्तु, अत्र पश्यन्तु, अथ कौमुदीमेव पश्यन्तु। अस्तु, काशिकामेव पश्यन्तु। आदेशः कथनम्, अन्वादेशानुकथनम्। इदम् अन्वादेशविषयस्य आदेशः भवत्यनुदात्तस्तृतीयादौ विभक्ति आभ्यां छात्राम्। अश् इति आदेशः यः क्रियते खलु, सः अनुदात्तोऽपि विधीयते तेन इत्यस्य विषयः। आदेशः भवति अनुदात्तः तृतीया अश् इति अशादेश अनुदात्तः। अश् षित् अस्ति, तस्य अ अवशिष्यते। अतः आभ्यां छात्राभ्यां रात्रिरधीता अथो आभ्याम् अहरप्यधीतं, तर्हि अत्र आ इति अश् आदेशेन एतत् समस्यते, एतद् सिद्ध्यति। अस्मै छात्राय कम्बलं देहि, अथोऽस्मै शाटकमपि देहि, एवं रीत्या तत्र अस्ति। इदं शब्दस्य अश् इति आदेशः प्रसङ्गः। इदमः अन्वादेशविषयस्य अशादेशः भवति, स च अनुदात्तः भवति तृतीयादेशः। अतः सः तु आदौ एव अनुदात्तः अस्ति। अनुदात्तस्य उदात्तता कथम्? अत एव अन्वादेशप्रसङ्गे एषा विभक्तिः अप्रकृतसूत्रेण विहिता विभक्तिः उदात्ता कर्तुं न शक्यते अन्वादेशप्रसङ्गे, तत्र अनुदात्तविधानप्रसङ्गात् इत्यस्ति विषयः मान्यः। अत्र च अन्तोदात्तात् इत्यनुवर्तते। तर्हि इदं शब्दः यदि अन्तोदात्तः एव नास्ति अन्वादेशप्रसङ्गे तत्र अशादेशेन, तर्हि तस्मात् परतः कथं वा विभक्तिः उदात्ता कर्तुं शक्यते? उदात्तात् परतः खलु सा स्यात्। एवं सम्बन्धः अस्ति। तस्य उदाहरणानि अपि अत्र प्रदत्तानि सन्ति। अन्वादेशे उदात्तः न भवति, एतस्य उदाहरणानि उक्तानि सन्ति। यथा प्रते बभ्रू इत्यस्ति, माभ्यां गा अनु। अत्र पश्यन्तु, माभ्याम् इत्यत्र विचारः, मा आभ्याम् एवमस्ति अत्र विचारः। मा आभ्यां कश्चन वेदमन्त्रांशः। तर्हि आभ्याम् इति इदम् इत्येतस्य शब्दस्य तृतीयविभक्तेः रूपं भवति। तत्र इदम् इत्यस्य अश् इति आदेशः जातः भवति। अश् षित् अभ्यां सुपि च इत्यादिकं कृत्वा आभ्याम् इति जायते। तर्हि अन्वादेशकारणात् प्रकृते भ्याम् इति या विभक्तिः अस्ति, सा विभक्तिः उदात्ता न भवति। यतः तत्र अन्तोदात्तात् शब्दात् परतः एषा विभक्तिः नास्ति। अस्मिन् सूत्रे अन्तोदात्तात् इत्यपि अनुवर्तते। सद्यः सूत्रं यत् पठितम् अस्माभिः, तस्मात् एतत् प्रत्युदाहरणम् अस्ति। अन्यथा अत्रापि अन्तोदात्तता स्यात्, वैपरीत्यं स्यात्। अन्तः उदात्तः स्यात्, आ इति अनुदात्तः स्यात्, तन्मा भूते तदर्थं विशेषः उच्यते। अन्वादेशे एष विषयः नास्ति। तर्हि पश्यन्तु, इदमोऽन्वादेशेषु अनुदात्तस्तृतीयादौ इत्यत्र उक्तस्य अनुदात्तविधानस्य कथमत्र सम्बन्धः स्वरप्रकरणेऽपि अस्ति? कथं कथं लक्ष्याणि सूत्रकारस्य अत्युत्कृष्टबुद्ध्या शास्त्रं जालवत निर्माय साध्यन्ते इति विशेषः। अवगम्यते वा? आं महोदय, बहु सम्यक् अवगतम्। आम् आं महोदय। सम्यक्। तर्हि ऊडिदं पदाद्यः पुनरैद्युभ्यः इत्यत्र ऊढविषये चर्चा जाता, इदं विषये चर्चा जाता, पदादिविषये चर्चा। ते पदादयः के? तेऽपि पठिताः सन्ति अस्माभिः पूर्वं। तत्र सूत्रं स्मारयन्नस्ति। पद्दन्नो मासृन्निषसंयोषं दोषन्यकञ्चकन्नुदन्नासञ्छस् प्रभृतिषु इत्येवं सूत्रं पठितमासीत् खलु। तेन एते पदादयः पठ्यन्ते इति षट् पदादयः। सम्यक्। प्रथम षट् एव गृह्यन्ते अत्र व्याख्यानात्।
पद् दत् नस् मास् हृत् निष् एते। तर्हि किमपि नास्ति एक पाद इति अकारान्तस्य स्थाने पद् इति आदेशः पूर्वं पठितः खलु। अतः पद्भ्यां भूमिः। अत्र पद् एतस्मात् परतः भ्यां यः अस्ति तत्र तस्य भ्यां विभक्तिः उदात्ता भवति, ततः शेषनिघातः भवति, पद्भ्याम् इति सिद्ध्यति। दत् आदेशे दद्भिः किमपि नास्ति, भिस् उदात्ततां भजते, अन्यत् अनुदात्ततां भजते। दद्भिर्न जिह्वा, ततः हम्म, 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 दद्भिर्न जिह्वा। अहरहर जायते मासि मासि। तर्हि एकक्षणं पद दत्त नस्, नसः उदाहरणम् अत्र न दत्तम् अस्ति, तदपि भवेत् वस्तुतः। नसो प्राणाः एवं पाठभेदः दृश्यते। तत्र नसः इत्यत्र अन्तोदात्तता अवगन्तव्या। तदनन्तरं कः आदेशः, पदादिषु मास आदेशः, तस्य उदाहरणमिदमस्ति। अहरहर जायते मासि मासि, तर्हि अत्रापि मासि मासि, अत्र मासि इत्यत्र ङी विभक्तिः या अस्ति तस्याः उदात्तता भवति, ततः अनुदात्तं पदमेकवर्जमित्यादिकं भवति। एवं स्वरव्यवस्था अस्ति। ततः हृत्, हृत् आदेशः हृदयशब्दस्य स्थाने भवति खलु, तस्य उदाहरणमुक्तं। मनश्चिन्मे सर्वेपि वेदमन्त्रांशाः एते। हृदः इत्यस्ति, अत्र ङसि पञ्चमी विभक्तिः अस्ति, अस् अवशिष्यते, हृद अस्। अत्रापि तर्हि अन्तोदात्तता भवति, शेषनिघातः। सम्यक् एतत् पदादिविषये उक्तम्। एतावान् विषयः स्पष्टः? आं महोदय स्पष्टम्। आम् आं महोदय। ततः ऊडिदं पदाद्यप् अप् अप् अप्, तर्हि अप् अर्थात् अप् इत्येतस्य उदाहरणं वदामि। ग्रन्थकारः इति कथयति अप् इति च तत्र पकारान्तः भवति, एवं खलु। अपां फेनेन, पश्यन्तु, फेनः वेदे अपि उक्तः अस्ति। समुद्रे तत्र तरङ्गाणां तटे सङ्घर्षणेन फेनोत्पत्तिर्जायते खलु, अथवा इदानीं तु गृहे गृहे फेनकं भवति, सोप् इत्यादिभिः, शेम्पू इत्यादिभिः यद् उत्पद्यते तत् भवतु। तर्हि अपां तावदेव, आं विभक्तिः उदात्ता भवति, ततः शेषनिघातः, तावदेव। ऊर्ध्वं पदाद्यप्पु, पुं पुं पुं, हा, तस्य उदाहरणमस्ति। अभ्रातेव पुंसः, अत्रापि पुम् इति अस्ति। षष्ठी एकवचने ङस्, अन्तोदात्तता, शेषनिघातः। ऊडिदं पदाद्य पुंरै, पुंरै, रै, रै शब्दः धनार्थकः। राया वयं, तृतीया एकवचने राया इति भवति खलु, क्षणवेग। तर्हि राया इत्यत्रापि तथैव व्यवस्था। रायो धर्ता विवस्वतः, उदाहरणद्वयं दत्तं। राया रायो, राया इत्यत्र तृतीया, रायः इत्यत्र पञ्चमी वा षष्ठी वा प्रथमा द्वितीया बहुवचनं वा भवितुमर्हति, वेदे द्रष्टव्यम्। तर्हि अत्र अत्र उदात्तता, अत्र च उदात्तता, अपि च शेषनिघातः, तावदेव। दिव् अन्तिमः शब्दः दिव् इति अस्ति खलु, न हा, ऊडिदं पदाद्यपुंरैद्युद्भ्यः, हा सत्यं, दिव अन्तिमः। उपत्वाग्ने दिवे दिवे इत्यस्ति। तर्हि दिव शब्दात् चतुर्थी भवति, दिवे उदात्तता अपि च शेषनिघातः, तावदेव इति अस्य सूत्रस्य विशेषः। स्पष्टम् अन्यः? हरिः ओम्। आम् आम् आम्। सम्यक्। श्रुतं ननु महोदय? किमिति? न, मया तत्र आम् इत्युक्तं, तद् भवद्भिः श्रुतं वा इति मया पृष्टमासीत्। न श्रुतं, न श्रुतम्, अधुना भवत्या उक्तम्। अस्तु, भवतु। वंशीमहोदयायाः तु श्रुतमासीत्, भवतु। स्पष्टं खलु? अस्तु, आम् इत्युक्तं, भवतु, उत्तमम्। इदानीम् अग्रे किं सूत्रमस्ति तत् पश्यामः। ऊडिजातम् अष्टनो दीर्घात् इत्यपि पश्यामः।
हा अष्टनः पञ्चम्यन्तं दीर्घात् इत्यपि पञ्चम्यन्तम् अस्य चर्चा अनुवृत्तेः आवश्यकताकारणात् अष्टाभ्य औष् इत्येवं तत्र शब्दाधिकारे जाता भवति परन्तु स्वरसम्बद्धमिदं सूत्रम् अतः अत्र पठ्यते अञ्चेश्छन्दस्य सर्वनामस्थानमित्यतः सर्वनामस्थानमित्येन वर्तते कर्षात्ततो मह्योन्तुदात्तः इत्यतः उदात्तः सावेकाचस्त्रियाद्रिविभक्ति इत्यतः विभक्ति इत्यनुवर्तते सूत्रस्य अर्थः अष्टनशब्दः यदा दीर्घान्तः भवति तदा तस्मात् परतः शसादिर्विभक्तिः उदात्ता भवति इति भावः अष्टाभिर्दशभिः वेदे प्रयुक्तम् अस्ति तर्हि अष्टन्भिस् अष्टन अष्टन आविभक्तौ इत्यनेन अष्टन् इत्यत्र नकारस्य आत्वं भवति दीर्घः भवति अष्टाभिस् तर्हि भिस् विभक्तिः या अस्ति सा उदात्ता भवति अन्यः शेषनिघातः भवति अत्र अनुदात्तचिह्नानि स्थापनीयानि वस्तुतः तेन एतावानेव विशेषः स्पष्टम् शसादि आमेन शिष्यसादि उक्तं किल आमां तदेव आम् तद् अनुवृत्त्यार्थः आयाति अस्तु हा अनुवृत्त्या असर्वनाम आगच्छामि असर्वनाम हा इत्यपि स्थानानि खलु असर्वनामस्थानम् अतः सत्यं सत्यम् हा ततः अस्माकं क्रमे हा अस्ति अग्रिमं सूत्रं शतुरनुमो नद्यजाती इत्यस्ति एतत् किं कथयति पश्यामः शतुरनुमोः एतत् सूत्रं शतुः शतुः इति पदमस्ति आदौ खलु एतत् षष्ठीविभक्तेः एकवचनान्तम् अनुमः इत्यपि न शतुः इति पञ्चमी विभक्तेः एकवचनान्तम् अनुमः इति शतुः विशेषणम् इत्यपि पञ्चम्यन्तम् ततः नद्यजादि नद्यजादी नदी च अजादिश्च नद्यजादी प्रथमविभक्तेः द्विवचनान्तम् न अनुम् अनुम् तस्मात् अनुमः एवं पञ्चम्यन्तम् अत्र अस्ति अनुमः इति शतुः विशेषणं शतुः इति शत्रुप्रत्ययस्य पञ्चम्यान्त शत्रुशब्दस्य ऋकारान्तस्य पञ्चम्यन्तम् अस्ति नदी च अजादिश्च नद्यजादी तदपि अवगतमेव अच्च आं महोदय अच् अच् किमिति क्षम्यतां महोदय भवद्भिः अवगतमेव इति उक्तं चेत् अस्तु तदा अस्तु मया अस्तु अस्तु आम् इति सम्यक् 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 चिन्ता नास्ति वक्तुं शक्यते अच् आदौ यस्य सः अजादिः नदी च अजादिश्च नद्यजादि एवं विग्रहः अवगन्तव्यः तर्हि अत्रापि तदेव अन्तोदात्ता त्रिपदात्यासूत्रात् अन्तोदात्तात् इत्यनुवर्तते अञ्चेश्छन्दस्य सर्वनामस्थानम् इत्यतः सर्वनामस्थानम् उदात्तः अनुवर्तते विभक्तिः इत्यनुवर्तते सर्वम् अनुवर्तते तस्य सूत्रार्थः द्रष्टव्यः अनुं यः शत्रुप्रत्ययः शत्रुप्रत्ययस्य नुं विधानमस्ति खलु शप् शनोर् नित्यम् इत्यादिकं सर्वमस्ति खलु आच्छिनद्योर्नुम् इत्यादिनं विधानं तत्र पूर्वं पठितमस्ति शब्दाधिकारे भवतु शत्रुप्रत्यय अनुम् अनुं यः शत्रुप्रत्ययः तदन्तात् अन्तोदात्तात् परा नदी नदी नाम नदीसंज्ञकः शब्दः अजादिश्च सः भवेत् परा नदी अजादिश्च एवं खलु अन्तोदात्तात् परः नदीसंज्ञकः नदीसंज्ञकः परा नदी एकक्षणं किमुच्यते शत्रुप्रत्ययान्तः तदन्तात् अन्तोदात्तात् परा नदी नाम तस्मात् अन्तोदात्तात् परतः नदी अपेक्षिता नदीसंज्ञकः कश्चन अपेक्षितः अजादिश्च सः भवेत् शसादिर्विभक्तः अजादिश्च शसादिर्विभक्ति उदात्ता स्यात् पश्यामः उदाहरणे इतोपि स्पष्टीभविष्यति विषयः
किमस्ति? अच्छारव प्रथमा जानति इति। हम्म? अच्छारव, अच्छा धातुः अपि अस्ति प्रायः एकः। अच्छारव प्रथमा जानति, तर्हि अत्र जानति इत्यत्र अस्ति विषयः। हम्म, हम्म। परन्तु तत्र अजादिस्तु नास्ति ननु महोदय। पश्यामः, एकवारं पश्यामः, सूत्रस्य सङ्गतिमपि कुर्मः। जानति इत्यत्र विचारः चेत् तर्हि ज्ञाधातोः शत्रुप्रत्ययः भवति। श्ना अत्र विकरणप्रत्ययः भवति। ज्ञाजनोर्जा इत्यनेन जादेशः भवति। आकारस्य श्नाभ्यस्तयोरात इत्यनेन आकारस्य लोपः भवति। जा न अत्। हम्म? अत्र च नुमपि न भवति। सम्यक्। जान अत्, सम्यक्। जान अत् इति उगिदन्तः एषः शब्दः। अतः उगितश्च इत्यनेन ङि प्रत्ययः भवति। जान अत् इ जानति इति जायते, सुप्रत्ययः आयाति। अत्र नुमपि न भवति, अतः नुमविधायकानि यानि सूत्राणि सन्ति तेषाम् अत्र निमित्तानि न सन्ति। अपि च यः शत्रुप्रत्ययः अस्ति अत् इति, एषः शत्रुप्रत्ययः अस्ति। प्रत्ययात् प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्पितौ। सुप् नास्ति, पिदपि नास्ति एषः। अतः उदात्तः तु भवति, अन्तोदात्तः एषः शप् प्रत्ययः भवति। अस्मात् शपः परतः अत् इति यः शप् अस्ति, तस्मात् शपः परतः नदीसंज्ञकः अपि अस्ति एव। कः? ई। सम्यक्। अतः प्रकृते हम्म, ई इति अस्ति खलु। तर्हि इदानीं पश्यन्तु, सूत्रार्थस्य अत्र सङ्गतिं कुर्मः। अनुमः यः शत्रुप्रत्ययः, सम्यक्। अत्र नुम् नास्ति, शत्रुप्रत्ययः। तदन्तात् अन्तोदात्तात्, अन्तोदात्तता अपि अस्ति। कथं? प्रत्ययः परश्च आद्युदात्तश्च इत्युक्तं खलु। उदात्तः अस्ति प्रत्ययः शत्रु इति। सुप् पित्, सुप् प्रत्ययः अपि नास्ति एषः। शत्रु पित् अपि नास्ति। सम्यक्। अन्तोदात्तात् परा नदी, अस्मात् परतः नदी अपि अस्ति। सा का अस्ति? ई। यतः तत्र नदीसंज्ञाविधायकं सूत्रं किं? यूस्त्याख्यौ नदी इति खलु। यू तत्र किम्? ई उ। दीर्घः इ, दीर्घः उ, तो दीर्घान्तः। दीर्घ ईकारान्त, दीर्घ उकारान्तः। नदी। अजादिश्च व्यपदेशीपदभावेन एषः अजादि अपि अस्ति एव। न न न, एकक्षणम्। अजादिश्च भवतु। शसादिर्विभक्तिः उदात्ता स्यात्। शसादिविभक्ति कुत्र अस्ति अत्र? शसादिर्विभक्तिः तु अत्र कुत्रापि नास्ति। एकक्षणम्, अन्यत्रापि विचारः अस्ति। व्याख्यातारम् अनुसरामः। तत्र किम् अस्ति? ज्ञानजनोर्जा इति जादेशः, श्राम्यसुर आकारलोपः। अत्र प्रत्ययस्वरेण शत्रन्तम् अन्तोदात्तम् अवगतम्। अग्रे यद् एतेन वक्तव्यं तन्नोक्तम्। अस्तु, तर्हि वयम् इतोपि शीर्षासनं किञ्चित् कुर्मः। वदामि। जानति, तर्हि शसादिः न त्यजादि। शसादि इति अर्थः आगतः कुतः? अनुवृत्त्या। हाँ, अञ्चेश् अञ्चेश्छन्दस्य सर्वनामस्थानम् असर्वनामस्थानम् इत्युक्तम्। एकक्षणं वदामि। अहं किञ्चित् पौस् कुर्वन् अस्मि रिकार्ड्, विचिन्त्य कथयामि। भवन्तः अपि चिन्तयन्तु तावत्। महोदय भवतां ध्वनिः श्रूयमाना नास्ति। मया मध्ये पौस् मध्ये कृतम् अस्ति। कर्जनं। पॉज कृतं पौस् महोदयेन। कृतवान् अस्मि। किञ्चित् चिन्तनं कुर्वन् अस्मि, विचिन्त्य कथयामि।
भवन्तः अपि तावता चिन्तनं कुर्वन्तु, निमेषाभ्यन्तरे आगच्छामि। आं मान्यः, आगच्छन्तु इदानीं वदामि। विषयद्वयमस्ति मान्यः अत्र, यस्य उदात्तविधानं करणीयं, शसादिविभक्तेः एव उदात्तविधानमिति न। श्रूयते अधुना, श्रूयते? आं महोदय श्रूयते। आम् आम्। एकक्षणं, रिकार्डिङ्ग् जायमानमस्ति वा मया? रिकार्डिङ्ग् जायमानमस्ति खलु? जायमानमेव अस्ति। यदा भवद्भिः पास् कृतं तथापि तत्र फ्लक्चुयेशन् आसीत् एवं तस्य। वा? अस्तु अस्तु, तर्हि पश्यन्तु, विषयद्वयमस्ति, सूत्रार्थं पुनः पश्यन्तु। अनुं यः शत्रुप्रत्ययः तदन्तात् अन्तोदात्तात् परा नदी, सा अत्र लब्धा का ई। सम्यक्। अपि च एकः एषः विषयः, अपि च अजादिश्च शसादिविभक्तिः, विषयद्वयमस्ति। अत एव अत्र नद्यजादी इतरेतर योगद्वन्द्वः अस्ति खलु। शसादिषु विभक्तिषु या विभक्तिः अजादिः, सा, तस्य उदाहरणम् अग्रे आगच्छेत्। अपि च अन्तोदात्तात् परतः या नदी, नदीसंज्ञकः यः वर्णः, सः कः भवति? का भवति? उदात्ता भवति। नाम नदी, नदी उदात्ता भवति, अजादिः शसादिर्विभक्तिः च उदात्ता भवति। विषयद्वयस्य अत्र उदात्तविधानं क्रियमाणम् अस्ति। तर्हि अत्र आयान्तु, नदी उदात्ता भवति, तस्य उदाहरणम् अस्ति अच्छारवं प्रथमा जानति। शप् अस्ति, क्षन्तव्यं, शत्रु अस्ति, शत्रु प्रत्ययात् परतः ई अस्ति। एषः ई कथं लब्धः? कस्य सकाशात् लब्धः? ङीप् सकाशात्, ङीपः सकाशात् लब्धः अस्ति। ङीप् कीदृशः अस्ति? पित् अस्ति। पितः, पित् अस्ति इति कारणात् अनुदात्तौ सुप्पितौ इत्यनेन अस्य अनुदात्तता प्राप्ता। परन्तु शत्रुनुमोनद्यजादित्यनेन उदात्तविधानं कृतम्। उदात्तविधानं यदा अस्य ईकारस्य कृतं, ततः शेषनिघातेन जा न इत्यत्र विद्यमानस्वरद्वयम् अनुदात्तं भवति इति एकम् उदाहरणं। तर्हि सूत्रार्थस्य एतावतः अंशस्य, कस्य? अनुं यः प्रत्ययः तदन्तात् उदात्तात् परा नदी उदात्ता स्यात्। वाक्यद्वयमस्ति सूत्रे। एकं वाक्यमेतत्, नदी उदात्ता स्यात्। द्वितीयं वाक्यं यदस्ति, अजादिर्विभक्तिः उदात्ता स्यात्, तस्य उदाहरणं तु अग्रे द्रक्ष्यामः। एतत् प्रथमसूत्रस्य वाक्यद्वयोपेतस्य सूत्रार्थस्य प्रथमस्य वाक्यस्य उदाहरणं स्पष्टं वा मान्यः? आं महोदय स्पष्टम्। समीचीनम्। वंशी महोदय, भवत्यापि महोदय? क्षम्यतां महोदय, दूरवाणी बहु। आगतवती। अग्रे गच्छामः। हा, कृपया। हा। अग्रे अत्र उदाह्रियते कृण्वते इति। कृण्वते इत्यस्य विषये पश्यामः। कृञ् हिंसायाम् इति धातुः भवति। कृ, कृ अवशिष्यते, शत्रुप्रत्ययः भवति, श्नु इति विकरणप्रत्ययो भवति। क्रि नु शत्रुप्रत्ययः, क्रि नु अत् यण भवति कृण्वत्, ऋवर्णान्नस्य णत्वं वाच्यमित्यनेन णत्वं भवति कृण्वत्। चतुर्थी विभक्ते एकवचने ङे इति आगच्छति। कृण्वत् ए इति स्थिते अधुना सूत्रार्थस्य समन्वयनं पश्यन्तु। अनुं यः शत्रुप्रत्ययः, कृण्वत् इत्यत्र शत्रुप्रत्ययस्य नुम् न जातः अस्ति, यत् प्राप्तिरेव न भवति, निमित्तानि न सन्ति। शप्शनोर्नित्यं वा अच्छिनद्योर्नुम् इत्यादिकं वा प्रत्ययः। तदन्तात् नाम कृण्वत्, अपि च उदात्तात्, कृण्वत् इति उदात्तता अपि अस्ति एव तस्य, आद्युदात्तश्चैतन्येन शत्रुप्रत्ययस्य। पराशसादिर्विभक्तिः, अजादिः अस्ति एषा शसादि, शसादिर्विभक्ति का अस्ति यत्र ङे, तस्य किमवशिष्टम् ए, एषा च अस्ति उदात्, एषा च
अनुदात्ता प्राप्ता केन अनुदात्तौ सुप्पितौ इत्यनेन परन्तु तं तद् अनुदात्तत्वं प्रबाध्य शतुरनुमोनद्यजादि इत्यनेन उदात्तविधानं क्रियते ततः शेषनिघातः भवति कृ व वकारोत्तरवर्ती अकारः एषः अनुदात्तः भवति ते अर्थात् ज्ञे इत्यस्य यः एकारः सः तु उदात्तः एव भवति इति भावः स्पष्टम् आं महोदय स्पष्टम्। हा अत्र इदानीम् अन्यत् प्रत्युदाहरणम् उच्यते हा अन्तोदात्तात् किं दधति इत्यस्ति हम्म हा अग्रेपि कथति अभ्यस्तानामादिः इत्याद्युदात्तः पश्यन्तु अत्र धातुः कः भवति धा लुधाय धारणपोषणयोः तर्हि तस्य द्वित्वादिकं कृत्वा द्वित्वस्य तत्र किं भवति अभ्यस्तसंज्ञा भवति उभे अभ्यस्तम् इत्यनेन तर्हि पूर्वं सूत्रं पठितमस्ति अस्माभिः अभ्यस्तानामादित्यनेन आद्युदात्तः अस्ति कः दधत् इति शब्दः अन्तोदात्तः अपेक्षितः परन्तु अन्तोदात्तत्वस्य अपवादः अभ्यस्तानामादिः इति पूर्वं पठितः अतः आद्युदात्ततायाः अन्तोदात्ततायाः अभावात् प्रकृते अन्यानि निमित्तानि सर्वाणि सन्ति चेदपि दधति इत्येतस्मात् परतः या नदी अस्ति ई तस्याः उदात्तविधानं हा तस्याः उदात्तविधानं न भवति खलु तस्मात् परतः विद्यमानायाः विभक्तेः उदात्तता न भवति इति अत्र आशयः प्रकृतिसूत्रं न प्रवर्तते इति भावः अत एव तत्र अन्तोदात्तात् इत्येतस्य अनुवर्तनस्य प्रयोजनं भवति मान्याः तर्हि अनुदात्तः एव भवति एषः ति इत्यत्र विद्यमानः ईकारः अनुदात्तः एव भवति केन अनुदात्तौ सुप्पितौ इत्यनेन ततः शेषनिघातः एवं खलु किञ्च अभ्यस्तानां क्षन्तव्य अभ्यस्तानामादित्यनेन आद्युदात्तता अस्ति खलु शेषनिघातः यदा भवति तर्हि उदात्तादनुदात्तस्य स्वरितः इत्यनेन धकारोत्तरवर्ती अकारः स्वरितः जायते ततः एकश्रुतिः अत्र भवति अतः ति इत्यत्र अनुदात्तता न श्रूयते इत्यपि अवगन्तव्यम् स्पष्टम् तदेव अग्रे उच्यमानमस्ति न अग्रे तु अन्यः विचारः अस्ति अन्यानि दलकृत्यानि सन्ति एतद् दलकृत्यं स्पष्टं वा न श्रूयते कस्यापि शब्दः न मया न श्रुतं महोदय पुनः श्रोष्यामि तत्र अस्तु अन्ते तत्र अस्तु नव्या महोदय भवत्या श्रुतं मया तु श्रुतं महोदय। महोदय महोदय मम ध्वनिः श्रूयमाना अस्ति वा? तत्र मम कृते तत्र लो नेट्वर्क् इति दर्शयन् अस्ति। मध्ये मध्ये कट् जातं परन्तु तत्र मुख्यतया मया श्रुतमेव परन्तु अधुना एव किञ्चित् लो नेट्वर्क् इति दर्शयन् अस्ति परन्तु मम सैड् तु नास्ति इति अस्ति। तथा वा अस्तु तर्हि आम् परन्तु श्रुतं तु मया श्रुतं परन्तु किञ्चित् तत्र ब्रेक् अभवत् परन्तु तत्र शब्दानां खण्डनं तु न जातम् इत्यतः श्रुतं मया। अस्तु तर्हि एतत् दलकृत्यं स्पष्टं खलु आं महोदय एतत् स्पष्टमस्ति। अग्रिमदलकृत्यम् अस्ति अनुमः किं तुदन्ति इति तुदन्ति इत्यत्र अन्यत् सर्वम् अस्ति परन्तु नुम् अस्ति अनुमः इत्युक्तम् अतः अत्र विभक्तिः उदात्ता न भवति किं कथयति एकादेशोऽत्र उदात्तः इति कथयति कुत्र तुदन्ति इत्यत्र वा केन एकादेशः अस्ति अदुपदेशात् परत्वात् छतुः लसार्वधातुकमिति निघातः इति अस्ति तर्हि तुद् हा तुद् इत्यनेन श इति विकरणप्रत्ययः भवति खलु तुदादिभ्यः शः श्रूयते खलु श्रूयमाणमस्ति खलु आं महोदय सम्यक् तुदादिभ्यः श इत्यनेन विकरणप्रत्ययः भवति खलु तुद् अ पुनः शत्रुप्रत्ययः शतुः अत् अवशिष्यते तुद् अ अत् पुनः अत्र तुद्
अ अत अत इत्यत्र नुमागमः अपि भवति। तुद अ अन्त इ, नुमागमे अन्त इति जायते। ततः अतो गुण इत्यनेन पररूपम् इत्याख्यः एकादेशः क्रियते। तुदा अन्ति इत्यत्र पररूपं भवति, तुदन्ति इति जायते। अतः प्रकृते नुम् अस्ति, अतः ङीप् यः अस्ति सः उदात्तः न भवति। किं कथयति? एकादेशोऽत्र उदात्तः, यः एकादेशः अस्ति सः अत्र उदात्तः अस्ति। उदात्तः केन अस्ति? तद् शत्रुप्रत्ययस्य एव तेन रूपं गृहीतं खलु, एकादेशेन परादिवद्भावेन अन्तादिवच्च इति सर्वं पठितं स्यात्। अतः किमस्ति? आद्युदात्तश्च इत्यनेन उदात्तः। ततः कथयति अदुपदेशात् परत्वात्, तत्र सूत्रमस्ति तास्यनुदात्तिं इतदुपदेशाल्लसार्वधातुकन्निमनोः, तत्र अदुपदेशचर्चा कृता अस्ति। अदुपदेशात् परतात् शतुः लसार्वधातुक इत्यंशेन तत्र तस्मिन्नेव सूत्रे पठितम् इति निघातः, नाम निघात अनुदात्तता अनुदात्तविधानं भवति इति सूत्रम् अन्यत्र पठितमस्ति। तास्यनुदात्तिं इतोदेशात् इत्यादिकम्। विषयः एषः एव अस्ति, नाम अत्र नुमागमः जातः अस्ति, अतः कारणात् शत्रुर्नो नद्यजादित्यस्य प्रवृत्तिः न भवति, विभक्तिः उदात्ता न भवति, तावदेव। अवगम्यते? हैं जी? हा इति उक्तवती महोदय। अस्तु अस्तु, तर्हि अद्य अहं चिन्तयामि एतावत् पर्याप्तम्। अन्तिमं सूत्रं तु तदेव अस्ति न महोदय, शतुरनुमो तद् यजाति। आम् आम्। हा, तत् श्रोष्यामि, मध्ये तत्र न श्रुतं अस्तु, सम्यक्। उदात्तेन हल्पूर्वात् इति श्वः द्रक्ष्यामः। तर्हि अद्य एतावत् भवतु, मङ्गलं कुर्मः। कश्चन प्रश्नः? न महोदय, प्रश्नस्तु नास्ति नास्ति। नास्ति नास्ति अस्तु महोदय। अस्तु, तर्हि मङ्गलं कुर्मः। श्रौत्रार्हन्ति च निर्महर्षिभिरहर्दिवम् ओष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च स्वरप्रकरणस्यास्य अस्माकं क्रमे नवमः पाठः एषः प्रवृत्तः। अग्रिमे पाठे पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।